आपदामपहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। हरलीलावताराय शङ्कराय वरोजसे कैवल्यकरुणाकल्पतरवे गुरवे नमः। अत्र बहवः संस्कृताध्यापकाः वयं स्मः इति कारणतः यदि अहं संस्कृतेन कथयामि चिन्ता नास्ति इति चेत् संस्कृतेन कथयामि। संस्कृतेन अर्थावगमनं कष्टाय भवेत् इति अस्ति चेत् किञ्चित् हिन्दीभाषया अपि वक्तुं प्रयत्नं करोमि। किं करोमि? कां भाषाम् आश्रित्य कथयामि? समीचीनम्। वेदान्तभारती इति या संस्था इदानीम् अत्र उल्लिखिता मुख्यरूपेण समाजे एकताम् आनेतुम् एकात्मभावं प्रसारयितुम् उपनिषत् सिद्धान्तः यः अस्ति तं सिद्धान्तं श्री शङ्कराचार्याः स्वग्रन्थेषु उल्लिखितवन्तः। विशिष्य तत्र स्तोत्रेषु एनं भावं ते प्रकटितवन्तः। एनम् अंशं मनसि स्वीकृत्य विशिष्य एतावत्पर्यन्तं समग्रे कर्णाटके स्तोत्राणां पाठनं, तेषां सामूहिकसमर्पणं, तेषाम् अर्थविवरणं, तेषां वैशिष्ट्यम् अवलम्ब्य पुस्तकानां प्रकाशनम्, एवं क्रमेण कार्यं कुर्वती आगतवती वेदान्तभारती। तत्रापि सौन्दर्यलहरी स्तोत्रं मुख्यरूपेण स्वीकृत्य अभियानं वेदान्तभारती कार्यकर्तारः एतावत्पर्यन्तं कर्णाटके कुर्वन्तः आसन्। तत्र कारणमिदं वयं जानीमः, स्तोत्रपारायणेन जनानाम् अत्यन्तं मुख्यरूपेण सौलभ्यं भवति। स्तोत्रं यद्यपि संस्कृतभाषया भवति अथापि संस्कृतज्ञानं विना सर्वेपि समाजे स्तोत्रपारायणं कर्तुम् अर्हन्ति। इदमेकं मुख्यं सौलभ्यं। द्वितीयं, स्तोत्रपारायणं तु अस्माकं समाजे अनादिकालतः प्रचलति। तद्विषये जनानां विश्वासः श्रद्धापि अस्ति। कारणं किम् इत्युक्ते स्तोत्रपारायणेन भगवान् सुप्रीतः भवति, अनुवृण्णः अपि इति श्रद्धा सर्वेषां, वयं जानीमः। अतः जनाः झटिति सुलभरूपेण एतत् स्वीकुर्वन्ति। इदं द्वितीयं। तृतीयम्, अर्थज्ञानं विना अपि स्तोत्रपारायणद्वारा ते फलं प्राप्नुवन्ति। यथा तेषां मनसि अनुग्रहः भवति परमात्मनः स्तोत्रपारायणेन इति अस्ति, तत्तु वस्तुगत्या अनुभवेपि ते अनुभवन्ति। इति कारणतः अपि जनाः शीघ्रं स्तोत्रं स्वीकुर्वन्ति। उदाहरणार्थं सौन्दर्यलहरी स्तोत्रं प्रायः भवन्तः अपि जानीयुः, किञ्चित् कठिनम् अस्ति, उच्चारणं कठिनं, क्लिष्टानि पदानि सौन्दर्यलहर्याम्। इदानीं पञ्चस्तोत्राणि अस्माभिः आरभ्य प्रार्थनारूपेण उक्तम्। किन्तु एकवारं यदि अभ्यासः भवति
तदा कठिनमपि स्तोत्रं जनाः अवश्यम् अङ्गीकुर्वन्ति, कारणं तत्र फलं शीघ्रं प्राप्नुवन्ति इत्येव। अतः वेदान्तभारती कार्यकर्तारः एतत् मनसि स्वीकृत्य सर्वेभ्यः सामान्येभ्यः अपि यथा स्तोत्रं ते पठितुं शक्नुवन्ति तथा अवकाशं कल्पयित्वा अभियानरूपेण एतद् आन्दोलनं कर्णाटके इदानीं कृतवन्तः। तत्र मुख्यरूपेण यथा इदानीं मया उक्तं, भगवत्पादैः स्तोत्रेषु अपि एकात्मभावं सर्वत्र प्रकटीकृतमस्ति। ते प्रकटीकृतवन्तः भगवत्पादाः। एकात्मभावस्य प्रकटनं द्विधापि भगवत्पादैः सर्वत्र प्रकटीकृतः। एकं तु ये वयं स्मः अस्मासु एकात्मभावना उदीयात् तथा प्रयत्नः, अथवा वास्तविक रूपं तत्र तदर्थं ते दर्शितवन्तः भगवत्पादः। उपनिषत्सु अपि तद् सः विचारः उक्तः। अन्यः अंशः, देवेषु अपि यद्यपि 33 कोटिदेवताः इति संख्या अस्माभिः उच्यते, अथापि एको देवः सर्वे भूतेषु गूढः इत्यादि श्रुतिवाक्यानि यथा कथयन्ति, तथा देवः अधिकः नास्ति, अधिकाः देवाः न सन्ति, एकः एव देवः, किन्तु उपासनार्थं बहूनि रूपाणि इति तु शास्त्रस्य निर्णयः। तम् अंशं भगवत्पादाः स्तोत्रेषु अपि सर्वत्र प्रदर्शयन्ति। ते श्रीरामस्य स्तोत्रं कृतवन्तः, विशुद्धं परं सच्चिदानन्दरूपम् इति। शिवस्य विषये भवन्तः जानन्ति, शिवानन्दलहरी इत्यादि बहूनि स्तोत्राणि शिवस्य विषये रचितानि। देव्याः विषये अपि तदेव, केवलं सौन्दर्यलहरी न, देवी भुजङ्गस्तोत्रमस्ति, एवमेव वेदपाद त्रिपुरसुन्दरी स्तवः इति अस्ति, देवी भुजङ्गप्रयागस्तोत्रमस्ति, एवं बहूनि स्तोत्राणि देवी विषये अपि सन्ति। अन्यासु अन्यासां देवतानां विषये अपि स्तोत्राणि कृतानि, किन्तु सर्वत्र उपास्य देवस्य पृष्ठतः अथवा तत्र तात्विकरूपेण एक एव देवः, चेतनं चैतन्यं सच्चिदानन्दरूपम् एकमेव इति सर्वत्र प्रतिपादयन्ति। एवञ्च यः स्तोत्रं पठति तस्य मनसि देवः एकः, केवलम् उपासनार्थं भिन्नभिन्नरूपाणि, न केवलं तावत् स एक एव देवः अस्माकं सर्वेषां हृदये तिष्ठति। अतः अन्यम् अहं न अवश्यम्, अन्यस्य विषये अहं द्वेषं न कुर्याम्। कारणं किं, तत्रापि अहमेव वर्ते, अन्यः नास्ति इति भावना सर्वेषां मनसि यदा भवति तदा तु अवश्यम् अन्तरङ्गेऽपि एकात्मभावं सर्वे आनेतुं शक्नुवन्ति। नो चेत् कदाचित् व्यवहारदृष्ट्या अनुकूलं स्यात्, व्यावहारिकरूपेण एकात्मभावः भिन्नभिन्नप्रकारेण भवितुमर्हति, भोजनेन भवितुमर्हति, वेषेणापि एकात्मभावः भवितुमर्हति, वयं जानीमः तत्सर्वं। किन्तु अन्तरङ्गतः एकात्मभावः तदा भवति यदा अन्तरङ्गे एतादृशः विचारः अथवा एतादृशं तात्विकं तत्र रूपं मनसि दृढं तिष्ठति, तदा एव भवितुमर्हति। स्तोत्रद्वारा तदिदानीं भवति इति तु अस्माकम् अनुभवे अस्ति कर्णाटकेषु। श्रीशङ्करभगवत्पादाः तेषां कृतौ अथवा कृतिषु सर्वत्र एनं भावम् उभयथापि एकात्मभावम् आनेतुं महान्तं यत्नं, महान्तम् उपदेशं कृतवन्तः इति तु अस्माकं सौभाग्यम्, अस्माकम् अनुग्रहः इत्येव वयं भावयामः। अतः समाजे सर्वेषु कालेषु अपि यो विषयः अपेक्षितः एकात्मभावः, तं भावं वयम् आनेतुम् अत्यन्तं सुलभतया आनेतुं वयं शक्नुमः इति कारणतः इदम् अभियानं सर्वत्र इदानीं स्वीकृतमस्ति। सौन्दर्यलहरी विषये अहं कथयामि चेत्, सौन्दर्यलहरी विषये एकात्मभावस्य यथा अत्र अवकाशः विशेषतः दर्शितः, सौन्दर्यलहर्यां तु आरम्भतः अपि भगवत्पादाः देव्याः तत्र विविधरूपेण सम्बोधनं कुर्वन्ति।
हे मातः इति वदन्ति, हे जननी इति वदन्ति, एवमेव गिरिजे इति कथयन्ति, पर्वतराजपुत्री इति कथयन्ति, एवं भिन्नभिन्नप्रकारेण सम्बोधनं कुर्वन्ति अम्बायाः। किन्तु सामान्यतः वयं तत्र पश्यामः प्रायः पार्वत्याः विषये एव, परमेश्वरस्य पत्नीविषये एव तत्र वर्णनं स्तुतिं तत्र कृतवन्तः भगवत्पादाः इति भवितुम् अर्हति। किन्तु स्वयम् अनन्तरं 97तमे स्तोत्रे 97th श्लोके भगवत्पादाः कथयन्ति गिरा माहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगम निस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी इति स्तुतिं कृतवन्तः। कोऽर्थः अस्य? हे मातः, भवतीं केचन विद्वांसः वेदज्ञाः आगमज्ञाः वदन्ति सरस्वती इति वदन्ति, केचन महालक्ष्मी इति कथयन्ति, अन्ये गिरिजा इति कथयन्ति। एतत् सर्वं समीचीनं, किन्तु भवत्याः स्वरूपं तुरीया कापि त्वं दुरधिगम निस्सीम महिमा, भवत्याः वास्तविकं स्वरूपं तु तुरीयस्वरूपं परब्रह्म महिषी भवती अस्ति इति तत्र उपनिषत्सु यः सिद्धान्तः दर्शितः, यः सिद्धान्तः दर्शितः तं सिद्धान्तं तत्र अन्ते प्रतिपादयन्ति इत्यस्य अर्थः एकात्मभावदृष्ट्या अत्यन्तं समीचीनः अयं श्लोकः अथवा इयं स्तुतिः इति तत्र नास्ति सन्देहः। एवमेव फलदृष्ट्या मातृरूपेण अत्र स्तुतिः कृता, न केवलं तावत् श्रीविद्या रहस्यम् अत्र योजयित्वा श्रीशङ्करभगवत्पादाः स्तुतिं कृतवन्तः इति कारणतः एकैकोऽपि तत्र श्लोकः अथवा एकैकमपि स्तोत्रं मन्त्रसमानं कार्यं करोति। प्रायः भवन्तः श्रुतवन्तः स्युः सौन्दर्यलहरीस्तोत्रे सर्वेषु स्तोत्रेषु बीजाक्षराणि योजितानि भगवत्पादैः। पञ्चदशाक्षरी मन्त्रस्य बीजाक्षराणि सन्ति, परिवारदेवतानां ये मन्त्राः भवन्ति तेषां बीजाक्षराणि भवन्ति। न केवलं एतद् भवानी बीजाक्षरं भवानी मन्त्रस्य अथवा भुवनेश्वरी मन्त्रस्य एवम् अन्येषामपि मन्त्राणां बीजाक्षराणि अत्र योजितानि इति कारणतः मन्त्रजपं वयं यदि कुर्मः तदा कीदृशानि फलानि वयं प्राप्तुं शक्नुमः, तादृशान्येव फलानि स्तोत्रपारायणेन अपि वयं प्राप्तुं शक्नुमः। इति तु महान् लाभः सौन्दर्यलहरी पारायणेन इत्यत्र नास्ति सन्देहः। अन्यच्च सौन्दर्यलहर्यादि सर्वेषु स्तोत्रेषु श्रीशङ्करभगवत्पादाः उपनिषत् सिद्धान्तं प्रतिपादितवन्तः इति कारणतः एतस्य पारायणेन स्तोत्रस्य पारायणेन सर्वेषाम् अन्यानि फलानि ते शीघ्रं प्राप्नुवन्तु मा प्राप्नुवन्तु, मनसः तृप्तिः मानसिकी शुद्धिः अवश्यं सर्वे प्राप्नुवन्ति इति तु सर्वेषाम् अनुभवे अस्ति इति कारणतः जनाः शीघ्रं सौन्दर्यलहरी स्तोत्रं कष्टे सत्यपि उच्चारणे क्लेशः तत्र दृश्यते, अथापि वयं यं रागं योजितवन्तः सर्वेषाम् अनुकूलाय भवतु इति तेन रागेण लक्षशः जनाः इदानीं पारायणं कुर्वन्तः सन्ति। अतः वेदान्तभारती दक्षिणामूर्त्यष्टकं, श्रीरामभुजङ्गप्रयारस्तोत्रम्, एवमेव गौरीदशकं, हरिमीडे स्तुतिः इतोपि कठिना एव, किन्तु हरिमीडे स्तुतिमपि इदानीं लक्षशः जनाः कर्णाटकेषु पारायणं कुर्वन्ति। कारणम् अभियानद्वारा अस्माभिः तस्य महत्त्वं प्रतिपादितम् इत्येव। अयम् एकः भागः। द्वितीयः भागः इदानीम् अस्माकं निर्देशकमहोदयैः श्रीमद्भिः श्रीधरहेगडे महोदयैः उक्तमस्ति, विवेकदीपिनी विषये उक्तमस्ति। विवेकदीपिनी अभियानविषये तैः उक्तमस्ति, किन्तु अहं तु विवेकदीपिनी विषये किञ्चित् भवताम् अवधानं तत्र भवतु इति कारणतः वक्तुमिच्छामि। विवेकदीपिनी पुस्तकं दत्तं किम्? रत्नोत्तरत्नमालिकायाः सङ्ग्रहः अयं ग्रन्थः। अत्र 37 श्लोकाः भवन्ति। अत्र इदानीं भवन्तः पश्यन्तु, प्रथमश्लोकः अस्ति, कः खलु नालङ्क्रियते
दृष्टादृष्टार्थ साधन पटीया अमुया कंठस्थितया प्रश्नोत्तर रत्नमालिकया इति आरंभ भवति। ये तो पहले श्लोक है। इसका मतलब क्या? शंकराचार्य जी यहाँ कहते हैं दृष्टादृष्टार्थ साधन पटीया। दृष्ट फलम इसका अर्थ है ऐहिक फलम, अदृष्टार्थ फलम स्वर्ग मोक्ष इत्यादि शब्दैः यं यत् फलं वयं वदामः तादृशं फलं। नाम प्रश्नोत्तर मालिका में जो श्लोक है उसका अध्ययन करने से अथवा अनुष्ठान में आचरण में रखने से हमें लाभ, दो भी लाभ, वो ऐहिक फल भी मिल सकता है और आवश्यक फल नहीं पारमार्थिक फल भी हम प्राप्त कर सकते हैं। ऐसी श्लोक है यहाँ, यानी इसका महत्व हम जान सकते हैं, ये मेरा विश्वास है। आरंभ में ही शंकराचार्य ने कहे, न केवल अंत में आप देखिए अभी फलश्रुति शंकराचार्य कथिता इत्येषा कंठस्था प्रश्नोत्तर मालिका येषाम् मुक्ताभरणा इव ते विमलाश्च आभान्ति सत्समाजेषु। ये अंतिम श्लोक है। एतस्य श्लोकस्य अर्थः अस्ति श्री शंकराचार्याणां विषये ते केवलं वेदान्तोपदेशं कृतवन्तः इति सर्वेषां भावना। अनन्तरं चतुर्षु आम्नाय पीठेषु एकात्मभावम् आनेतुं ते प्रयत्नं कृतवन्तः। पद्भ्यां समग्रे देशे बहुवारम् अटितवन्तः इति शंकराचार्य विषये एतावदेव वयं वदामः। किन्तु वस्तुगत्या उत्तम समाजस्य कल्पना शंकराचार्याणां कीदृशी आसीत् इति अत्र ज्ञायते। पश्यन्तु, केवलं समाजः न, अत्र कथयन्ति शंकरभगवत्पादाः सत्समाजः, सज्जनानां समाजः। शंकरभगवत्पादानां नेत्रयोः पुरतः केवलं समाजः न, वयं किं वदामः, समाजः समाजः समाजः, समाजे एकभावः एकात्मभावः, समाजस्य उद्धारः इति वयं कथयामः अथवा मनसि स्वीकृत्य वयं वदामः। किन्तु भगवत्पादाः सत्समाजेषु सर्वे, तस्मिन् समाजे सर्वे सज्जनाः, सर्वे साधकाः, उत्तमाः इत्यर्थः। तादृशे समाजे प्रश्नोत्तरत्नमालिकायां ये गुणाः उक्ताः तान् गुणान् स्वायत्तीकृतवन्तः यदि भवेयुः, सः समाजः कीदृशः भवेत् इति चिन्तयतु। तादृशं समाजं मनसि स्वीकृत्य भगवत्पादाः ये इदं पठन्ति ते तु अवश्यं सत्समाजेषु मुक्ताभरणा इव विमलाश्च आभान्ति, परिशुद्धाः सन्तः ते शोभन्ते इति अत्र फलम् अन्ते उक्तवन्तः। आरम्भे वदन्ति फलद्वयमपि भवन्तः प्राप्नुवन्ति एतस्य पठनेन, अन्ते वदन्ति एतादृशः अत्युत्तमः समाजः निर्मितः भवति इत्यत्र नास्ति सन्देहः इति अन्ते कथयन्ति। अतः वेदान्तभारती मध्ये ये विचाराः आगच्छन्ति तान् विचारान् वयं छात्रान् यदि बोधयामः, ते खलु अग्रिमसमाजस्य प्रजाः। प्रायः हरियाणा मध्ये तथैव सन्ति इति भावयामि। इदानीन्तन छात्राः एव अग्रिमसमाजस्य प्रजाः। अतः ते अवश्यम् एतान् गुणान् स्वायत्तीकुर्वन्ति, तदा तु उत्तमः समाजः अवश्यं भवत्येव इति कारणतः विवेकदीपिनी वयं सर्वासु शालासु पाठयन्तः स्मः। एतस्य उभयस्यापि सौन्दर्यलहरी अभियानस्य तथा विवेकदीपिनी अभियानस्य विषये इदानीम् एवं चिन्तितवन्तः वेदान्तभारती कार्यकर्तारः समग्रे देशे इदं कार्यं करणीयं, सर्वेषु राज्येषु इदं कार्यं करणीयं, तत्रत्य आस्तिकानां तथा सन्यासिनां सहायेन इति इदानीं विचारः कृतः। अयम् एकः भागः। अपरः मुख्यः भागः अद्य मया वक्तव्यः। अयोध्या विषये वयं सर्वे जानीमः। अयोध्यायाम् इदानीं श्रीराममन्दिरं तु निर्मीयमाणं वर्तते। केषुचित् दिनेषु अथवा मासेषु तत्र श्रीरामस्य प्रतिष्ठा भवति। प्रतिष्ठोत्तरम् अयोध्या प्रपञ्चस्य एकं केन्द्रं भवति, नास्ति तत्र सन्देहः। इदानीं केन्द्रं जातं,
प्रतिष्ठानन्तरं जनाः तत्र अवश्यम् आगच्छन्ति। तेन अयोध्या तु प्रपञ्चस्य महत् केन्द्रम् एकं भवति। तत्रत्यानां गणनानुसारम् अथवा सर्वकारस्य निश्चयानुगुणं प्रतिष्ठोत्तरं प्रतिदिनम् अयोध्यायाम् 1,00,000 जनाः बहिः विद्यमानाः यात्रारूपेण यात्रिकाणां रूपेण तत्र आगच्छन्ति प्रतिदिनमिति। इदानीं व्यवस्थादिकं कुर्वन्तः सन्ति। रोड्, इलेक्ट्रिसिटी, वाटर् सप्लै इत्यादिकं सर्वं प्रतिदिनं 1,00,000 जनाः अयोध्यायाम् इतः परं भवन्ति इति मत्वा इदानीं व्यवस्था क्रियमाणा वर्तते। अतः वेदान्तभारती कार्यकर्तारः एव चिन्तितवन्तः अयोध्यायां श्रीरामस्य विषये इदानीं यथा प्रपञ्चः समग्रः प्रपञ्चः तत्र केन्द्रीकृतम् अस्ति, तेन सह यदि एकात्मभावस्यापि प्रसारः तत्र क्रियेत तदा तु अवश्यं सहजरूपेण प्रपञ्चस्य सर्वे एकात्मभावविषयेपि ज्ञानं प्राप्तुं शक्नुवन्ति। तदर्थं तत्र श्री शङ्करभगवत्पादानाम् एकः देवालयः, एवमेव एकं संशोधनकेन्द्रम् अध्ययनकेन्द्रं च तत्र आरम्भणीयम् इति इदानीं चिन्तितम्। देवालयः अन्यत्रापि शङ्कराचार्याणां देवालयः भवति, किन्तु अयोध्यायां यः देवालयः निर्मीयमाणः स तु अन्यत्र यथा देवालयः तथा न भवति। किन्तु देवालयविग्रहः भवति, पूजादिकं भवति, किन्तु यः कोऽपि भक्तः तत्र गच्छति चेदपि सः शङ्कराचार्याणां विषये शङ्कराचार्याः समाजविषये किं कृतवन्तः मुख्यरूपेण इति कल्पनां स्वीकृत्यैव बहिः यथा आगच्छेत् तथा देवालयस्य विन्यासः रच्यते। अयं देवालयस्य विशेषः सङ्ग्रहरूपेण कथयामि चेत्। एवमेव संशोधनकेन्द्रेपि प्रपञ्चे एकेपि इच्छन्तु ते अल्पप्रमाणेन अल्पकालेन अध्ययनं कर्तुम् इच्छन्ति वा तदर्थं कोर्स्, तदर्थं पाठ्यक्रमः। यदि दीर्घकालम् अध्येतुम् इच्छन्ति वा उपनिषत् सिद्धान्तं तदर्थं काचन व्यवस्था पाठ्यक्रमः। एवं विभागः क्रियते, तत्र अध्ययनार्थम् अवकाशः दीयते। एवमेव संशोधनं वर्तमानकाले अद्वैतसिद्धान्तस्य एकात्मभावस्य आवश्यकता एवं भविष्यत्काले तस्य आवश्यकता विषये नूतनतया संशोधनादिकं सर्वं करणीयं भवति। तादृशसंशोधनार्थं तत्र अवकाशः। एवमेव अन्यः विशेषः कः इत्युक्ते यद्यपि उपनिषत् सिद्धान्तः तत्र विशेषतः अध्ययनार्थम् अवकाशः कल्प्यते, किन्तु तस्मिन्नेव अवसरे श्रीशङ्करभगवत्पादैः येषां शास्त्राणाम् उल्लेखः स्वग्रन्थेषु कृतः, तद् बौद्धशास्त्रं वा भवतु, जैनशास्त्रं वा भवतु, अथवा आगमशास्त्रं वा भवतु, न्यायशास्त्रं, साङ्ख्यशास्त्रं, योगशास्त्रं, एवं बहूनि दर्शनानि तत्र उल्लिखितानि भगवत्पादैः। तेषां शास्त्राणां तत्र अध्ययनं तत्तत् शास्त्रीय अध्यापकानां पाठद्वारा एव क्रियते। प्रायः इदानीं भवन्तः जानीयुः सर्वत्र पाठशालासु अद्वैत वेदान्त अध्ययनं कथं भवति इत्युक्ते अद्वैत अध्यापकः भवति, सः स्वयं यावत् जानाति बौद्धविषये वा अथवा जैनविषये वा तावत् सः कथयति तावदेव, तदप्यधिकं न कथयति। मीमांसाशास्त्रं समग्रमधीत्य सः मीमांसा वाक्यानि कथयति इति नास्ति, किन्तु अयोध्यायां यदध्ययनकेन्द्रं भवति तत्र तु मीमांसा अध्ययनं यः कृतवान् तादृशस्य अध्यापकस्य पाठः भविष्यति। एवमेव अन्येषु शास्त्रेषु भविष्यति। एवं व्यवस्था करणीया इति चिन्तितम्। एवम् अध्ययनविषये वा भवतु अथवा देवालयविषये भवतु, एवं प्रकारेण तत्र विशेषकल्पना स्वीकृता अस्ति। तदनुगुणं तत्र निर्मातव्यम् इति इदानीं विचारः कृतः। तदर्थं श्रीशङ्कराचार्य वाङ्मयसेवा परिषत् इति एकं ट्रस्ट् काचित् संस्था इदानीम् आरब्धा, रिजिस्ट्रेशन् करणीयमस्ति। तस्याः संस्थायाः प्रमुखाः महासंरक्षकाः शृङ्गेरी शङ्कराचार्याः जगद्गुरु श्री भारतीतीर्थमहास्वामिनः एव महासंरक्षकाः सन्ति। अनन्तरं ट्रस्टीस् रूपेण महामण्डलेश्वराः केचन सन्ति, अन्येपि केचन सन्यासिनः तत्र ट्रस्ट् मध्ये भवन्ति। अनन्तरम् एकं कार्यचिन्तनमण्डली इति भवति। तस्यां मण्डल्यां 35 पर्यन्तं सन्यासिनः अपि भवन्ति, लौकिकाः अपि भवन्ति, गण्याः देशतः समग्रदेशतः तत्र भवन्ति। अनन्तरं महापोषकाणां कश्चन गणः भवति। तत्र अन्याः संस्थाः
उदाहरणार्थम् अमृतानंदमयी संस्था, चिन्मया मिशन, रामकृष्ण मिशन, स्वामी नारायण गुरुकुल, अस्माकं नामधारी समाजस्य जनाः, तेषां गुरवः, एवं बहवः आध्यात्मिक तथा धार्मिकाः धार्मिक मुख्याः गण्याः तत्र महापोषकमण्डल्यामपि भवन्ति। एतादृशी एका व्यवस्था इदानीं चिन्तिता। किन्तु अयोध्यायाः एतद् कार्यविषये एवं चिन्तितमस्ति। अयोध्याकार्यं कैश्चित् मठैः मिलित्वा अथवा काश्चन संस्थाः मिलित्वा कुर्वन्ति इति न, अपि तु सर्वेषां सहयोगेन तत्र निर्माणं भवति। निर्माणं नाम धनस्य विषये न, धनं वयं न पृच्छामः, ते स्वयं यच्छन्ति चेत् समीचीनं वयं स्वीकुर्मः। तत्र अकौण्ट् क्रियते, अकौण्ट् प्रति डैरेक्ट् ते RTGS द्वारा धनं प्रेषयितुम् अर्हन्ति अथवा चेक् द्वारा प्रेषयितुम् अर्हन्ति। वयं न पृच्छामः, धनं यच्छन्तु, अयोध्यायां कार्यं भवति, साहाय्यं यच्छन्तु, वयं न पृच्छामः। यदि इच्छन्ति भवन्तः दातुम् अर्हति इति वयं सूचनां यच्छामः, तावदेव। किन्तु तेषां सर्वेषां सहभागः समग्रे देशे प्रत्येकस्यापि सहभागः एतादृशरीत्या अपेक्षितः। कथमित्युक्ते भगवत्पादाः एकात्मभावं सर्वत्र उक्तवन्तः इति मया वारं वारम् उच्यमानमस्ति। भगवद्गीतां भगवान् अपि सर्वत्र एकात्मभावमेव उक्तवान् इति नास्ति सन्देहः। तत्र 6 अध्याये 29तमे श्लोके सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः इति यः श्लोकः अस्ति, अत्र एकात्मभावः एव प्रकटीकृतः। अतः एनं श्लोकं स्वीकृत्य वयम् अभियानसन्दर्भे सर्वे देशे ये केऽपि भवन्तु, सम्प्रदाय यः कोऽपि भवतु, 3 दिनानि यावत् अस्माभिः दिनानि सूच्यन्ते, 3 दिनानि यावत् प्रतिदिनं गृहे प्रत्येकः अपि घर में हर सदस्य सः अष्टोत्तरशतवारं पारायणं कुर्यात्। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि। पारायणस्य अन्ते एकां प्रार्थनां सः करोति। अयोध्यायां क्रियमाणं कार्यं चन्द्रं सूर्यं निरन्तरं ज्ञानप्रसारं कुर्यात्, निर्विघ्नतया कुर्यात् इति भगवतः प्रार्थनां करोति। इदम् अनुष्ठानं समग्रे देशे सर्वैः करणीयम्। एतत् करणं कथम्? इदानीम् अत्र यथा संस्कृतभारती अस्ति, अनन्तरं विश्वहिन्दुपरिषदः कार्यकर्तारः सन्ति, सामाजिककार्यकर्तारः वयं स्मः। अस्माकं संस्था अस्ति, वयम् अस्माकं संस्थाद्वारा सामान्यतः कार्यं कुर्मः। राममन्दिरस्य कार्यं वयं सर्वे सम्भूय कुर्मः। एवं सर्वं वयम् इदानीं कुर्वन्तः स्मः। किन्तु वयम् इदानीं श्री शंकराचार्य वाङ्मय सेवा परिषत् इदमिदानीम् आरप्स्यमाणा संस्था सा। अतः तस्याः संस्थायाः देशे मिशनरी न भवति, कार्यकर्तारः भवितुं नार्हन्ति। किन्तु एतत् कथं तैः करणम् इति पृष्टे सति एवं कल्पना स्वीकृता। अस्यां संस्थायां सन्ति महामण्डलेश्वराः, अनन्तरम् अखाडा जनाः सन्ति, आश्रमस्थाः सन्ति, आम्नायपीठाधिपाः सन्ति, अस्मादृशाः मठाधीशाः वयं स्मः। अतः अस्माकं भक्तानां द्वारा कारणम् अस्माकम् उत्तरदायित्वम्। उदाहरणार्थम् इदानीम् अहं योगानन्देश्वरस्य मठस्य मठाधीशः अस्मि। अस्माकं मठस्य सहस्र भक्ताः सन्ति, ते सर्वे एतद् अनुष्ठानं यथा कुर्युः अहं पश्यामि। इदानीम् अत्र गीताज्ञानमन्दिरमस्ति, अत्र अस्य आश्रमस्य बहवः भक्ताः सन्ति। एते अत्रत्य स्वामिनः स्वभक्तानां कारणं सर्वे मठाः अथवा सर्वाः संस्थाः स्वस्वभक्तानां द्वारा कारणं तु एतेषाम् उत्तरदायित्वं। सन्यासिनः एतद् उत्तरदायित्वं स्वीकृत्य समग्रे देशे कुर्युः, तदा सर्वेषां सहायं, तद् RSS वा भवतु, विश्वहिन्दुपरिषत् वा भवतु, अथवा तत्र अन्याः संस्थाः बह्व्यः सन्ति, वयं जानीमः। सर्वासां संस्थानां तत्र मेलनं कृत्वा यथा समग्रे देशे कोणे कोणे ग्रामेषु अपि गृहे गृहे एतत् अनुष्ठानम् अग्रिमदिनेषु स्यात्, तथा प्रयत्नः करणीयः इति इदानीं विचारः स्वीकृतः। अयम् एकः अभियानस्य एकं रूपं। द्वितीयं रूपमस्ति, अत्र संशोधनकेन्द्रं तु आरप्स्यते। तन्निमित्तं कश्चन ग्रन्थालयः भवेदेव, भवन्तः जानन्ति। ग्रन्थालयस्य निमित्तं स्वीकृत्य ग्रन्थाः प्रष्टव्याः जनानां समीपे इति अस्माभिः चिन्तितम्। अस्माकं ग्रन्थार्थं न, ग्रन्थस्तु धनं दत्त्वा क्रेतुं शक्नुमः,
धनं पृच्छन्ति धनं यच्छन्ति अथवा एकं लैब्ररी भवान् ददातु भवतः सेवा भवतु इत्युक्ते आनन्देन कुर्वन्ति। ग्रन्थस्तु सुलभेन लभ्यते। अस्माकं स उद्देशः न। भगवत्पादाः अध्यात्मज्ञानदानद्वारा समग्रे जीवने सर्वेषां जीवने च परिवर्तनम् आनीतवन्तः भवन्तः जानन्ति। अतः ज्ञानं तेषां हृदये भवतु, अनन्तरं शङ्करभगवत्पादानां कार्यविषये दृढा भावना उत्पन्ना भवतु इति कारणतः इदमेकं निमित्तं भवितुमर्हति इति मत्वा वयम् एवम् आह्वानं कुर्मः। प्रत्येकगृहात् एकः न्यूनातिन्यूनं ग्रन्थः वेदान्तग्रन्थः भवेत्। वेदान्तग्रन्थः यः कोऽपि भवतु, भाषा या कापि भवतु, वेदान्तग्रन्थः दानरूपेण ग्रन्थालयाय इति देयम् समग्रे देशे इति आह्वानं। तदा जनाः श्रद्धया ग्रन्थान् यच्छन्ति। तेन किं भवति, ओहो अयोध्याकार्यनिमित्तं मम गृहात् अहम् एकं ग्रन्थं दत्तवान् अथवा 10 ग्रन्थं दत्तवान् इति सदा सः स्मरति। तस्य अनन्तर परम्परा अपि तद् स्मर्तुम् अर्हति। अस्माकं मुख्यम् आवश्यकं समग्रे देशे पुनः एकात्मभावनायाः तत्र उदयः स्यात्, विचारः तत्र प्रसृतः स्यात् इति कारणतः वयं स्वीकृतवन्तः। इति कारणतः अवश्यम् एतेन भवति तत्र नास्ति सन्देहः। अतः इदम् अभियानस्य द्वितीयं रूपम्। अत्र अहमेव आरम्भे कथयामि, संशयद्वयम् अत्र उदीयात्। एकं तु नैव एवं जनाः यदि ग्रन्थाः यच्छन्ति, एकया रीत्या एव ग्रन्थाः आगच्छन्ति, किं कुर्वन्ति भवन्तः? सर्वे एकया रीत्या एव ग्रन्थं यच्छन्ति। तदा अयम् एकः। अन्यच्च यथेष्टं ग्रन्थाः आगताः, अधिकाः ग्रन्थाः आगताः, किं कुर्वन्ति? ग्रन्थाः व्यर्थाः भवन्ति खलु इति प्रश्नद्वयम् अवश्यं भवति। तस्य एवं चिन्तनम् अस्माभिः, ग्रन्थाः अधिकाः भवन्ति चेत् वयं तत्र स्थाने ग्रन्थालयम् आरम्भं कुर्मः। उदाहरणार्थं हरियाणाराज्ये इदानीं भवन्तः अपेक्षितग्रन्थानाम् अपेक्षया अधिकग्रन्थान् सङ्ग्रहं कृतवन्तः चेत् अधिकग्रन्थानां ग्रन्थालयः अत्रैव वयम् आरम्भं कुर्मः। ब्रांच रूपेण, शाखारूपेण, स्मरणिकरूपेण अयोध्याकार्यस्य स्मरणार्थं हरियाणाराज्ये वेदान्तग्रन्थालयः आरब्धः इति वयम् आरम्भं कुर्मः। तदा ग्रन्थानां व्यर्थता न भवति। अयम् एकः विषयः। एकरूपेण ग्रन्थाः आगताः चेत् किं कुर्वन्ति इति पुनः प्रश्नः। अत्यन्तं सरलम्। अस्माकम् अयोध्यानिमित्तं ये ग्रन्थाः अपेक्षिताः वयं सङ्ग्रहं कृत्वा तत्र प्रेषयामः। अन्यान् ग्रन्थान् अन्येषु राज्येषु वयं प्रेषयित्वा व्यवस्थां कुर्मः। ग्रन्थस्य हानिः, ग्रन्थस्य व्यर्थः ग्रन्थः यथा न स्यात् तथा अवश्यं वयं व्यवस्थां कुर्मः इति एवम् इदानीं चिन्तितवन्तः ग्रन्थाभियानस्य विषये। इतः परं तृतीयम् अभियानं, तृतीयस्य अभियानस्य स्वरूपमेव अस्ति। पुनरेकम् आह्वानं क्रियते अस्माभिः। आह्वानस्य स्वरूपमेव अस्ति। श्रीशङ्कराचार्याः भवतां ग्रामं यदि आगताः तत्र किं भवतां ग्रामे किं वदन्ति अस्ति अथवा किञ्चित् चिह्नम् आधारः किमपि अस्ति, अवश्यं केन्द्रं प्रेषयन्तु इति एकम् आह्वानं। समग्रे देशे इदं चिन्तनं भवेत्। मम ग्रामं भगवत्पादाः किम् आगताः स्युः, यतोहि तं ग्रामं गतवन्तः इति तत्र देवालये अस्ति चिह्नं, श्रीचक्रस्थापनं कृतवन्तः, परिवर्तनं कृतवन्तः, सर्वमस्ति। तस्मात् प्रदेशतः आगताः इति तत्र वदन्ति, तत्र आधारः अस्ति। अतः मध्ये ग्रामं ते अवश्यम् आगताः स्युः। मम ग्रामः मध्ये एव अस्ति, अत्र चिह्नं न स्यात् इदानीं, यतोहि सहस्रवर्षाणि अतीतानि खलु, ततोपि अधिकानि वर्षाणि अतीतानि। अतः नास्ति, किन्तु भगवत्पादाः आगताः स्युः, यतोहि तत्र गतवन्तः, इतः गतवन्तः, अतः गतवन्तः स्युः मम मार्गे, मम ग्राममार्गेपि इति जनानां भावना भवेत्, सर्वत्र चिन्तनं भवेत्। तदा नूतनाः विषयाः अपि अस्माभिः ज्ञातुं शक्याः। न्यूनातिन्यूनं समग्रे देशे भगवत्पादानां विषये, तेषां कार्यविषये पुनश्च भावना दृढा यथा स्यात् तथा करणीया। एतेन तृतीयेनापि अभियानेन इति एवं त्रिधा अस्माभिः अभियानस्य स्वरूपं चिन्तितम्। अहं तु वस्तुगत्या सौन्दर्यलहरी अभियानं, विवेकदीपिनी अभियानम्, अनन्तरम् अयोध्याविषये यदि अभियानम् अग्रे करणीयमस्ति, एतद्विषये सर्वत्र जनान् बोधयितुं प्रवासं कुर्वन्नस्मि। एवमेव मार्च 26-27 दिनाङ्कद्वयं द्वयोः दिनयोः काश्यां, वाराणस्याम् अस्माकं सन्यासिनां कश्चन समावेशः भविष्यति। समग्रस्य देशस्य सन्यासिनः तत्र आगमिष्यन्ति।
प्रथमदिने तु प्रमुखाः आगच्छन्ति, महामण्डलेश्वराः, अनन्तरम् अस्माकं ट्रस्ट् जनाः, अनन्तरं कार्यचिन्तनमण्डलीजनाः, अनन्तरं राज्यस्यापि एकैकः सन्यासी प्रमुखत्वेन अस्माभिः निर्णीयम् अस्ति, निर्णयं कुर्वन्तः स्मः। अतः तादृशाः प्रथमदिनं 26th आगच्छन्ति। 27th विशिष्य सर्वे सन्यासिनः काशी, प्रयाग, हरिद्वार, ऋषिकेश, अन्यस्मात् प्रदेशात् आगच्छन्ति। तत्र दिनद्वयमपि चिन्तनम् इदमेव, अभियानविषये चिन्त्यते। अग्रे सर्वत्र एकात्भावदृष्ट्या भगवत्पादानाम् एते उपदेशाः ये सन्ति स्तोत्ररूपेण, तेषां विशिष्य जनसामान्यानां बोधनं कथम् इति विषये विचारः क्रियते। सन्यासिनाम् अस्माकं कर्तव्यं किम्? अस्माकम् आश्रमस्य मठस्य कार्यं कुर्वन्तः एव, तद् परित्यज्य न, तेन सह इदं कथं कर्तुं शक्यते इति वयं सर्वे सम्भूय चिन्तयामः सन्यासिनः इति। तत्र सन्यासिनां समावेशः आहूतः अस्ति। तद्दृष्ट्यापि अहं सर्वत्र सन्यासिनां सम्पर्कमपि कुर्वन् अस्मि। तेन प्रकारेण ह्यः अत्र आगतः लुधियाननगरे कार्यक्रमः आसीत्, सम्यक्तया कार्यक्रमः सम्पन्नः। तावत्पर्यन्तं गोवातः अहं प्रवासम् आरब्धवान् अस्मिन् सन्दर्भे। वस्तुगत्या गत मे मासे अत्र आगन्तव्यम् आसीत्, किन्तु कोरोना आधिक्यकारणेन अहं तु मध्यप्रदेशतः निर्गतः, पुनः मठमेव गतवान्। अनन्तरम् इदानीं प्रस्थाय प्रवासं कुर्वन् आगतवान्। अतः मम कथनम् इत्थम् एव, एतावत्पर्यन्तं यत् कथितं सारांशरूपेण तद्। इतः परं भवतां केऽपि प्रश्नाः सन्ति चेत् अहं प्रश्नस्य उत्तरम् एतदवलम्ब्य प्रश्नः अस्ति चेत्, सन्देहः अस्ति चेत् अहं प्रश्नस्य उत्तरं वक्तुं प्रयत्नं करोमि। नो चेत् हरियाणा राज्ये वयं कथं कर्तुं शक्नुमः, अथवा न्यूनातिन्यूनं राज्यस्य अत्र न शक्यते चेत्, राज्यस्य अत्र सर्वे प्रतिनिधयः न सन्ति इति कारणतः कुरुक्षेत्रे वयं यत् कर्तुं शक्नुमः तद्विषये भवन्तः यदि एकं स्वरूपं सम्यक् चिन्तयन्ति सम्यक् भवति। कारणम् इदमस्ति, गोवा राज्ये इदानीं ते अभ्यासम् आरब्धवन्तः, सौन्दर्यलहरी, विवेकदीपिनी, तत्र बहु सम्यक्तया इदानीं प्रचलति। ते तु प्रायः नवेम्बर् तृतीय सप्ताहे, आगामि सप्ताहे तत्र महासमर्पणं ते कुर्वन्ति। ततः महाराष्ट्रे आगतवान्, पूनापत्तने बहु सम्यक् आसीत्। पुण्यपत्तने तु ते नवेम्बर् 3rd वीक् एव महासमर्पणं कुर्वन्ति। डिसेम्बर् 4 दिनाङ्के मुम्बापुर्यां 100,000 जनाः सम्भूय सौन्दर्यलहरी समर्पणं कुर्वन्ति। तत्रापि इदानीं कार्यम् आरब्धवन्तः। अहमदाबाद् नगरे 2nd वीक् डिसेम्बर् महासमर्पणं कुर्वन्ति। राजस्थाने अपि इदानीं निश्चितवन्तः समग्रे राज्ये करणीयमिति, तत्रत्य महामण्डलेश्वरादयः। एवमेव सर्वत्र इदानीं चिन्तनं प्रचलति। हरियाणा राज्ये कथं कर्तुं शक्नुमः? अहं वस्तुतः रोहतक् नगरे एकस्यां रात्रौ तत्र उषित्वा महामण्डलेश्वराः, विश्वेश्वरानन्दगिरयः, तेषाम् आश्रमे अहम् आसम्। अनन्तरम् अहं लुधियाना गतवान् अस्मि। किन्तु तत्र सर्वेषां सन्यासिनां विषये समावेशः इत्यादिकम् अवकाशः नासीत्। अतः एतद्दृष्ट्या न चिन्तनं, किन्तु विश्वेश्वरानन्दगिरयः अस्माकं समीपे सन्ति, ते तु अवश्यं साहाय्यं कुर्वन्ति। अनन्तरम् इदानीम् अत्र कुरुक्षेत्रे अहम् इदानीं भवतां पुरतः अस्मि। अतः इदानीं भवन्तः भवताम् अभिप्रायं कथयितुम् अर्हन्ति अथवा सन्देहं कर्तुम् अर्हन्ति। अकस्मात् संस्कृतेन मया अधिकमुक्तमिति कारणतः न ज्ञायते चेत् हिन्दीभाषया अनुवादं करोतु। मुख्यरूपेण आप बोल सकते हैं। स्वामी महोदय जी के द्वारा इदानीं जो कहा गया है उसका यद्यपि स्थूल रूप हम सबको समझ में आ गया होगा। 2-3 विषय, एक तो ये जो अपनी लघु पुस्तक है वेदांत भारती के द्वारा जो स्तोत्र रूप हैं, जो अपने पूज्य शंकराचार्य जी द्वारा विरचित हैं, उनका पूरे भारत में आप प्रचार प्रसार कर रहे हैं। उसका एक अभियान के रूप में इन स्तोत्र पाठों को घर घर पहुंचाने का काम किया। आज से थोड़ा पहले देखेंगे तो घर घर में स्तोत्र पाठ होता था, लेकिन बीच के कुछ ऐसे दौर रहा कि हम संस्कृत को कठिन मानते हुए और इन स्तोत्र पाठ से और अपनी ज्ञान परंपरा से हटते चले गए। तो ये 2 पुस्तकें, विवेक दीपिनी में तो बहुत सारे श्लोक हैं और श्लोकों में एक खासियत है कि उसके अंदर प्रश्न भी हैं और उत्तर भी छिपे हुए हैं। सीबीएसई की 10वीं कक्षा की पुस्तक मणिका में भी इसमें से 10 श्लोक पाठ्यक्रम में लगे हुए हैं। अभी वो पुस्तक कुछ कारण से हटा दी गई, द्वारा कभी लगेगी तो उसमें
10 श्लोकों में प्रश्न भी हैं। किम जीवनम अनवद्यम, जीवन क्या है? कलंक रहित जीवन, कलंक रहित जीना ही जीवन है। ऐसे उसमें प्रश्न भी हैं और उसी श्लोक के अंदर उत्तर भी है। तो इस तरह से ऐसे ऐसे पुस्तकों का, स्तोत्रों का आप प्रचार प्रसार का अभियान लेकर पूरे उत्तर भारत में और मध्य भारत में प्रस्थान किए हुए। दूसरा, अयोध्या जो अभी पुनः विकसित होकर और पूरी विश्व का एक आस्था का केंद्र बन चुका है, पहले से ही था लेकिन उसका नया रूप अब स्वरूप बनता जा रहा है। तो वहां पर भी अपने शंकर वाङ्मय परिषद का निर्माण करके एक पुस्तकालय और एक सभी जो वेदांत के ग्रंथ हैं उनका अध्ययन केंद्र वहां पर बनेगा। इस अभियान को लेकर के पूरे भारत में आप भ्रमण कर रहे हैं, प्रवास कर रहे हैं। अध्ययन संशोधन केंद्र, अध्ययन संशोधन केंद्र। एतेन क्रमेण भवान अद्य कुरुक्षेत्र आगतम पुनरोत्तकम लुधियाना इत्यादि स्थानों सर्वत्र सभी स्थानों पर जा करके आप प्रवास कर रहे हैं। इसी क्रम में आपके कुछ प्रश्न हैं तो आप स्वामी जी से पूछ सकते हैं। और मेरा एक प्रश्न था कि इस विवेक दीपिनी के जो अभी चर्चा हुई, मणि का एक पुस्तक है सीबीएसई में, उसमें 10 श्लोक सिलेबस में थे, लेकिन 3 साल पहले सरकार ने वो पुस्तक बदल दी, अब सेम उसी पुस्तक है। तो वो पुस्तक बहुत अच्छी थी, वो पुस्तक हटा दी गई, उसका ना कारण पता चला क्या हुआ। तो हम सब सरकार को लिखें या कुछ ऐसी बात रखें तो पुस्तक आ सकती है। दूसरा एक निवेदन था कि ऐसे ऐसी जो अमूल्य मोती के रूप में जो श्लोक हैं या जो भी चीजें हैं वो संस्कृत भाषा में, तो हम अपने बच्चों को विद्यालय में संस्कृत विषय लेने के लिए निवेदन करें तो ये बात बन सकती है। और ऐसे विद्यालयों में आग्रह भी करें कि आपके यहाँ संस्कृत नहीं है तो हम अपने बच्चों को नहीं पढ़ाएंगे, यहाँ ऐसे विद्यालय में लेके जाएंगे जहाँ संस्कृत अनिवार्य विषय हो। तब हमारी पीढ़ी जो है हमारी ज्ञान परंपरा से जुड़ सकती है। नहीं तो हमारी आने वाली पीढ़ियों को ये भी नहीं पता चलेगा कि हमारे ग्रंथ कौन से थे, हमारी ज्ञान परंपरा क्या रही। सभी राज्यों में जो ग्रंथालय